श्रीसूर्यकवचम्। श्रीसूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धित्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वमादित्यः कर्णयुगमकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री आदित्य कवचम् ओम अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदेच्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरे सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम
यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलमुवपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते अयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं समिता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री सूर्य हृदय स्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वं ममोङ्कारः शर्वरुद्रः सनातनः पुरुषः सनमहोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः
अम्बिकापतये तुभ्यं उमायाः पतये नमः। नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने। विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परम ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विहिनीं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धित्वा च महादेवो गणानामधिभो भवेत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टो बुधाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु भालकम्। सूर्यो व्यान्नयनद्वन्द्वमादित्यः कर्णयुगमकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं।
त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्य न मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदेच्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं गृहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्ताण्डो गलं पातु त्रिशाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलमु वपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते अयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं समिता स्वयं तेन प्रथमदत्तेन
वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीसूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वं ममोङ्कारः शर्वरुद्रः सनातनः पुरुषः सनमहोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरणमये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्य उवाच
सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्रित्वा च महादेवो गणानामधिभो भवेत् पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु कृणिर्मे पातु भालकम् सूर्यो व्यान्नयनद्वन्द्वमादित्यः कर्णयुगमकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री आदित्य कवचम् ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदेच्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं
सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्ताण्डो गलं पातु त्रिशाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलमुवपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते अयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं समिता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात्। श्री सूर्य हृदय स्तोत्र। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मंत्रेस्तु विविधैः सौरैः ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतं भूर्भुवः स्वं ममोङ्कारः शर्वरुद्रः सनातनः पुरुषः सनमहोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय
नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तमात्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजातये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यमृषिसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य विहिनीं विधिव जुहुयाज्जातवेदसं। ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। श्रीसूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपो भवेत्। पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टो बुधाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु कृणिर्मे पातु भालकं। सूर्यो व्यान्नयनद्वन्द्वमादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन मनसि वर्तते
ततत सर्वं भवेतस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्री आदित्य कवचम् ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदे छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः पालं च पातु मे आदित्यो लोचने पातु श्रुते पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यम च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ओरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलं पातु त्विषाम्पतिः पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलमु वपुः वेदत्रयात्मक स्वामिन् नारायण जगतपते अयातयामं तम कञ्चिद् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद् वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सतकर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं समिता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतिकृत्यो भवत्तदा ऋगादि सकलान् वेदान्
ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। श्रीसूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरैः ऋग्यजुः सामसम्भवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुरवीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परममापो ज्योतिरसोऽमृतम् भूर्भुवः स्वं ममोङ्कारः शर्वरुद्रः सनातनः पुरुषः सनमहोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मेढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यमादित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरणमये गृहे गुप्तमात्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्ष्याय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वा स्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजातये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्य मृषिसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य विहिनीं विधिव जुहुयाज्जातवेदसं ऋत्विकपुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पोतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः।